श्री सीतारामचन्द्राभ्यां नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणीविनायकौ। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। यस्य वेदमयी वाणी यस्य देवमयी तनुः यस्य ब्रह्ममयी दृष्टिः स गुरुः पातु मां सदा। श्री सीतारामचन्द्राभ्यां नमः। अथ द्वादशः सर्गः। ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुं मनोऽभवत्। ततः प्रणम्य शिरसा तं विप्रं देववर्णिनम् यज्ञाय वरयामास सन्तानार्थं कुलस्य च। तथेति च स राजानम् उवाच वसुधाधिपम् सम्भाराः सम्भ्रयन्तान्ते तुरगश्च विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। ततो ब्रवीन्नृपोवाक्यम् ब्राह्मणान् वेदपारगान् सुमन्त्रावाहय क्षिप्रम् ऋत्विजो ब्रह्मवादिनः। सुयज्ञं वामदेवं च जाबालिमथ काश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः। ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत्सतान् सर्वान् समस्तान् वेदपारगान्। तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्लक्ष्णं वचनमब्रवीत्। मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखं पुत्रार्थं हयमेधेन यक्ष्यामीति मतिर्मम। तदहं यष्टुमिच्छामि हयमेधेन कर्मणा ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहम्। ततः साध्विति तद्वाक्यं ब्राह्मणः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम्। ऋष्यशृङ्गपुरोगाश्च प्रत्युचुर्नृपतिस्तदा सम्भाराः सम्भ्रयन्तान्ते तुरगश्च विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। सर्वथा प्राप्स्यसे पुत्रान् चतुरोमित विक्रमान्। यस्य ते धार्मिकी बुद्धिः इयं पुत्रार्थमागता। ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम्। अमात्यानब्रवीत् राजा हर्षेणेदं शुभाक्षरम्। गुरूणां वचनात् शीघ्रं सम्भाराः सम्भ्रियन्तु मे। समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। शान्तैश्चाभिवर्धन्ताम् यथा कल्पं यथा विधि। शक्यः कर्तुमयं यज्ञः सर्वेणापि महीक्षिता। नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे। छिद्रं विमुगयन्त्येते विद्वांसो ब्रह्मराक्षसाः। विधिहीनस्य यज्ञस्य
सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेषु समाप्यते तथा विधानं क्रियतां समर्थः करणेष्विह तथेति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तमकुर्वत ततो द्विजास्ते धर्मज्ञम् अस्तुवन् पार्थिवर्षभम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथा गतम् गतेषु तेषु विप्रेषु मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वं विष्म प्रविवेश महामतिः इतिहासे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 12 सर्गः। श्री सीतारामचन्द्रार्पणमस्तु। अथ 13 सर्गः। पुनः प्राप्ते वसन्ते तु पूर्णः संवत्सरोऽभवत् प्रसवार्थं गतो यष्टुं हयमेधेन वीर्यवान् अभिवाद्य वसिष्ठं च न्यायतः प्रतिपूज्य च अब्रवीत् प्रश्रितं वाक्यं प्रसवार्थं द्विजोत्तमम् यज्ञो मे क्रियतां ब्रह्मन् यथोक्तं मुनिपुङ्गव यथा न विघ्नाः क्रियन्ते यज्ञाङ्गेषु विधीयताम् भवान् स्निग्धः सुहृन्मह्यं गुरुश्च परमो महान् बोढव्यो भवता चैव भावो यज्ञस्य चोद्यतः तथेति च स राजानम् अब्रवीत् द्विजसत्तमः करिष्ये सर्वमेवैतत् भवता यत्समर्थितम् ततो ब्रवीत् द्विजान् वृद्धान् यज्ञकर्मसु निष्ठितान् स्थापत्ये निष्ठितांश्चैव वृद्धान् परमधार्मिकान् कर्मान्तिकान् शिल्पकारान् वर्धकीन् खनकानपि गणकान् शिल्पिनश्चैव तथैव नटनर्तकान् तथा शुचीन् शास्त्रविदः पुरुषान् सुबहुश्रुतान् यज्ञकर्मसमीहन्तां भवन्तो राजशासनात् इष्टका बहुसाहस्री शीघ्रमानीयतामिति उपकार्यः क्रियन्ताञ्च राज्ञो बहुगुणान्विताः ब्राह्मणावसथाश्चैव कर्तव्यः शतशः शुभाः भक्ष्यान्नपानैर्बहुलैः समुपेताः सुनिष्ठिताः तथा पौरजनस्यापि कर्तव्याश्च सुविस्तराः आगतानां सुदूराच्च पार्थिवानां पृथक् पृथक् वाजिवारणशालाश्च तथा शय्यागृहाणि च भटानां महदावासा वैदेशिकनिवासिनाम् आवासा बहुभक्ष्या वै सर्वकामैरुपस्थिताः तथा पौरजनस्यापि जनस्य बहुशोभनं दातव्यमन्नं विधिवत् सत्कृत्य न तु लीलया सर्वे वर्णा यथा पूजां प्राप्नुवन्ति सुसत्कृताः न चावज्ञा प्रयोक्तव्या कामक्रोधवशादपि यज्ञकर्मसु ये व्यग्राः पुरुषाः शिल्पिनस्तथा तेषामपि विशेषेण पूजा कार्या यथा क्रमम् यैस्युः सम्पूजिता सर्वे वसुभिर्भोजनेन च यथा सर्वं सुविहितं न किञ्चित् परिहीयते तथा भवन्तः कुर्वन्तु
प्रीतियुक्तेन चेतसा। ततः सर्वे समागम्य वसिष्ठमिदमब्रुवन् यथेष्टं तत्सुवितं न किञ्चित् परिहीयते। यथोक्तं तत् करिष्यामो न किञ्चित् परिहास्यते। ततः सुमन्त्रमाहूय वसिष्ठो वाक्यमब्रवीत् निमन्त्रयस्व नृपतीन् पृथिव्यां ये च धार्मिकाः ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रांश्चैव सहस्रशः समानयस्व सत्कृत्य सर्वदेशेषु मानवान् मिथिलाधिपतिं शूरं जनकं सत्यवादिनं तमानय महाभागं स्वयमेव सुसत्कृतं पूर्वं सम्बन्धिनं ज्ञात्वा ततः पूर्वं ब्रवीमि ते। ततः काशीपतिं स्निग्धं सततं प्रियवादिनं सद्वृत्तं देवसङ्काशं स्वयमेवानयस्व। तथा केकयराजानं वृद्धं परमधार्मिकं श्वशुरं राजसिंहस्य सपुत्रं तम् इहानय। अंगेश्वरं महेश्वासं रोमपादं सुसत्कृतं वयस्यं राजसिंहस्य सपुत्रं तमिहानय। तथा कोसलराजानं भानुमन्तं सुसत्कृतं मगधाधिपतिं शूरं सर्वशास्त्रविशारदं प्राप्तिज्ञं परमोदारं सत्कृतं पुरुषर्षभं राज्ञः शासनमादाय चोदयस्व नृवक्षभान् प्राचीनान् सिन्धुसौवीरान् सौराष्ट्रेयांश्च पार्थिवान् दाक्षिणात्यान् नरेन्द्रांश्च समस्तानानयस्वः। सन्ति स्निग्धाश्च ये चान्ये राजानः पृथिवीतले तानानय यथा क्षिप्रं सानुगान् सह बान्धवान् एतान् दूतैर्महाभागैर् आनयस्त्वनुपाज्ञया। वसिष्ठवाक्यं तच्छ्रुत्वा सुमन्त्रस्त्वरितं तदा व्यादिशत् पुरुषांस्तत्र राज्ञामानयने शुभान्। स्वयमेव हि धर्मात्मा प्रयातो मुनिशासनात् सुमन्त्रस्त्वरितो भूत्वा समानेतुं महामतिः। ते च कर्मान्तिकाः सर्वे वसिष्ठाय महर्षये सर्वं निवेदयन्ति स्म यज्ञे यदुपकल्पितं। ततः प्रीतो द्विजश्रेष्ठस्तान् सर्वान् मुनिरब्रवीत् अवज्ञया न दातव्यं कस्यचित् लीलयापि वा अवज्ञया कृतं हन्यात् दातारं नात्र संशयः। ततः कश्चिदहोरात्रैः उपयाता महीक्षितः बहूनि रत्नान्यादाय राज्ञो दशरथस्य। ततो वसिष्ठः सुप्रीतो राजानमिदमब्रवीत् उपयाता नरव्याघ्र राजानस्तव शासनात् मयापि सत्कृताः सर्वे यथाहं राजसत्तम। यज्ञियं च कृतं सर्वं पुरुषैः सुसमाहितैः निर्यातु च भवान् यष्टुं यज्ञायतनमन्तिकात् सर्वकामैरुपरतैः उपेतं वै समन्ततः द्रष्टुमर्हसि राजेन्द्र मनसेव विनिर्मितम्। तथा वसिष्ठवचनात् ऋष्यशृङ्गस्य चोभयोः दिवसे शुभनक्षत्रे निर्यातो जगतीपतिः। ततो वसिष्ठप्रमुखाः सर्वे एव द्विजोत्तमाः
ऋष्यशृङ्गं पुरस्कृत्य यज्ञकर्मारभंस्तदा यज्ञवाटं गताः सर्वे यथा शास्त्रं यथा विधि श्रीमांश्च सह पत्नीभिः राजा दीक्षामुपाविशत् इति आशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे त्रयोदशः सर्गः। श्रीरामचन्द्रार्पणमस्तु। अथ चतुर्दशः सर्गः। अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरङ्गमे सर्वाष्टोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत ऋष्यशृङ्गं पुरस्कृत्य कर्मचक्रोर्द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः कर्म कुर्वन्ति विधिवद् याजका वेदपारगाः यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः चक्रुश्च विधिवत् सर्वम् अधिकं कर्म शास्त्रतः अभिपूज्य तदा हृष्टाः सर्वे चक्रुर्यथा विधि प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवद्दत्तो राज्ञा चाभिषुतो नखः मध्यन्दिनं च सवनं प्रावर्तत यथा क्रमम् तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः चक्रुस्ते शास्त्रतो दृष्ट्वा यथा ब्राह्मणपुङ्गवाः आह्वयाश्चक्रे तत्र शक्रादीन् विबुधोत्तमान् ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः गतिभिर्मधुरैः स्निग्धैः मन्त्राह्वानैर्यथा हतः एतावोत दुरावाह्य हविर्भागान् दिवौस्कसाम् न चाहुतमभूत् तत्र स्खलितं वा न किञ्चन दृश्यते ब्रह्मवत् सर्वं क्षेमयुक्तं हि चक्रिरे न तेष्वः सुशान्तो वा क्षुधितो वा न दृश्यते ना विद्वान् ब्राह्मणः कश्चित् नाशतानुचरस्तथा ब्राह्मणा भुञ्जते नित्यं नाथयन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते दीयतामन्नं वासांसि विविधानि च इति सञ्चोदितास्तत्र तथा चक्रुरनेकशः अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा अन्नपानैः सुवितास्तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्ताः स्म भद्रन्ते इति शुश्राव राघवः स्वलङ्कृताश्च पुरुषा ब्राह्मणान् पर्यवेशयन् उपासन्ते च तानन्ये सुमृष्टमणिकुण्डलाः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुस्वाग्मिनो धीराः परस्परजिगीषया दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदिताः नाषडङ्गविदासीन्
नावतो न बहुश्रुतः सदस्यास्तस्य वैराज्ञो नावाद कुशलो द्विजः प्राप्ते युपोच्छ्रये तस्मिन् षड्बैल्वाः खादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मातकमयोदिष्टो देवदारुमयस्तथा द्वावेव तत्र विहितौ बाहुव्यस्तपरिग्रहौ कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृताभवन् एकविंशति उपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिः एकैकं समलङ्कृताः विन्यस्ता विधिवत् सर्वे शिल्पिभिः सुकृतारूढाः अष्टास्त्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजिताः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैः शिल्पकर्मणि सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवस्तदुद्दिश्य दैवतम् उरगः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेवैतत् नियुक्तं शाश्वतस्तदा पशूनां 300 तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्य कौसल्यातं हयं तत्र परिचर्य समन्ततः कृपाणैर्विससारैनं त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होताध्वर्युस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्याथ वावातामपरां तथा पतत्रिणस्तत्र वपाम् उद्धृत्य नियतेन्द्रियः ऋक्विक्परमसम्पन्नः श्रपयामास शास्त्रतः धूपगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्नुदन् पापमात्मनः हयस्य यानि चाङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ पास्यन्ति विधिवत् समस्ताः षोडशद्विजः प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसो भाग इष्यते त्रयोश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोमहस्तस्य प्रथमं परिकल्पितम् उक्थ्यं द्वितीयं संख्यातम् अतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैवम् अतिरात्रौ च निर्मितौ अभिजित् विश्वजित् चैवम् आप्तो यामौ महाक्रतुः प्राचीं क्षेत्रे ददौ राजा दिशं सकुलवर्धनः अध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता
अश्वमेधे महायज्ञे स्वयंभू विहिते पुरा क्रतुं समाप्य तु तदा न्यायतः पुरुषर्षभः ऋत्विभ्यो हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्रहृष्टोऽभूत् श्रीमान् इक्ष्वाकुनन्दनः ऋत्विजस्तदब्रुवन् सर्वे राजानं गतकिल्बिषम् भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति न भूम्या कार्यमस्माकं न हि शक्ता स्म पालने रताः स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रियं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्या न प्रयोजनम् एवमुक्तो नरपतिर्ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दशतेभ्यो ददौ नृपः दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणम् ऋत्विजस्तु ततः सर्वे प्रददुः वसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्युचुर्मुदिता शुभं मुदिता भृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनरं कोटिसंख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमं कस्मैचिद् याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः प्रणाममकुरुतेन हर्षव्याकुलितेन्द्रियः तस्याशिषोऽथ विविधा ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं सर्नयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीत् दृश्यशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रत तथेति च तत् राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वहाः सतस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तमृष्य शृङ्गं पुनरप्युवाच इतिहासे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः। श्रीरामचन्द्रार्पणमस्तु। श्रीरामचन्द्रार्पणमस्तु। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। जय श्री राम।